వెల్కమ్ బ్యాక్. రమణీయ రామయ్య సిగ్గులకే సీతమ్మ కళ్యాణం మరి కాసేపట్లో నయన మనోహరంగా సాగబోతుంది. వరుడిగా రాములారు, వధువుగా సీతమ్మ మిథిలా స్టేడియానికి చేరుకున్నారు. ఆ జగదభిరాముడు జంటను చూసి భక్తజనం పులకించిపోతున్నారు. శ్రీరామ జయరామ జయ జయరామ అనే భక్తుల నామస్మరణతో దక్షిణ అయోధ్యాపురి ప్రతిధ్వనిస్తుంది. शुक्लपक्षे श्रीरामनवम्यां वादरस्तु भानुवासरे पुनर्वसु नक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकस्य आदिमध्यान्तरहितस्य गणितानेक दिव्यावतारस्य देवदेवोत्तरस्य कुटुम्बिना जगद्रक्षणार्थं लीलया अवतीर्णस्य श्री भद्राचल श्री सीता लक्ष्मण समेत श्री रामचंद्र स्वामिनः संवत्सर प्रयुक्त वसंत पक्ष नवरात्र ब्रह्मोत्सवाख्ये कर्मणि आन्वित तृतीय दिवसे श्री सीता लक्ष्मण समेत श्री भद्राचल श्री रामचंद्र स्वामिनः तिरुकल्याण महोत्सवाख्ये कर्मकरिष्ये जगदाचार्याणाम् उभय वेदान्ताचार्य प्रवर्तकानाम् श्री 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 त्रिदण्डी श्रीमन्नारायण रामानुज चिरंजीव स्वामी श्रीचरणानाम् मंगलाशासन पुरस्सरम् एवं अस्मिन् भारतदेशे वर्तमानानाम् सनातन धर्मावलम्बिनाम् सर्वासाम् प्रजानाम् सर्वेषाम् प्राणिनाम् च अस्मिन् भारतदेशे विद्यमानानाम् वैदिकानाम् पालकानाम् कर्षकानाम् कार्मिकानाम् च क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् धर्मार्थ काम मोक्ष चतुर्विध बल पुरुषार्थसिद्ध्यर्थम् अस्थितानाम् समस्त भक्तजनानाम् सकुटुम्बानाम् क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् समस्त कल्याणार्थम् समस्त मंगलार्थम् भद्राचल श्री सीता लक्ष्मण समेत श्री रामचंद्र स्वामिनः कैंकर्य रूपम् संवत्सर प्रयुक्त नवान्विक ध्वजारोहण तिरुकल्याण महोत्सवाख्ये कर्मणि आह्निक तृतीय दिवसे प्रातराराधनांगम् श्री सीताराम तिरुकल्याण महोत्सवं करिष्ये अंता చెప్పండి మమ కుటుంబస్య క్షేమ ధైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సమస్త दुरित उपशान्त्यर्थं समस्त मंगल अवाप्त्यर्थं लोक कल्याणार्थं भद्राचल सीता लक्ष्मण समेत श्रीरामचंद्र स्वामिनः कैंकर्य रूपम् सीताराम तिरुकल्याण महोत्सवम् आचार्य हस्तेन करिष्ये निर्मधनेन परिसमाप्त्यर्थम् श्री विश्वक्सेनाराधनं करिष्ये स्वपरितः धान्यपीठोपरि अलङ्कृतं कूर्चं निक्षिप्य कूर्चे सूत्रपति समेत श्री विश्वक्सेनमावाहयामि ओम् श्री कोदण्डरामस्वामिनः नवाह महोत्सवार्थं विश्वक्सेन प्रशासनात् गरुड दिव्याज्ञया च ध्वजारोहणादि अवभृतान्तम् अद्य सावधानेन सन्निधानं विधत्ताम् आगच्छ वस्तव्यम् निरुतेः अद्य एकता अद्य
ఏకతాళం ఏకతాళం